ओम अस्मत् सर्व गुरुभ्यो नमः। लक्ष्मीनाथ कृपा वलब्ध महती श्रीपान चरात्रागमान तत्तत्वैदिगतां त्रिकः प्रणयिनः पूज्या विलासाश्रयान भारद्वाज वत उपगायन सुधी शांडिल्य मौंज्यायनान पंच ऋषीन सह कौशिकान कुलगुरून वंदे महायोगिनः शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरतवक्त्राद्याः पारिषद्याः परशतं विघ्नं निघ्नन्ति सततं पुष्वक्सेनं तमाश्रये। हरिः ओं तत्सत् श्रीगोविंद गोविंद गोविंद अस्य श्रीभगवतः महापुरुषस्य विष्णोः आज्ञया प्रवर्तमानस्य अद्यब्रह्मणः द्वितीयवरार्धे श्रीश्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणेपार्श्वे अस्मिन्वर्तमाने व्यावहारिकप्रभवादि षष्ठिसंवत्सराणां मध्ये श्रीप्लवनाम संवत्सरे दक्षिणायने हेमन्तऋतौ चापमासे कृष्णपक्षे तृतीयायां शुभतिथौ सौम्यवासरयुक्तायां पुष्यमी नक्षत्रयुक्तायां श्रीविष्णुयोग श्रीविष्णुकरण शुभयोग शुभकरण एवं गुण सकलविशेषण विशिष्टायां अस्यां तृतीयायां शुभतिथौ श्रीभगवतः श्रीवासुदेवस्य दिव्याज्ञया प्रीत्यर्थम् अस्य देवदेवस्य भगवतो वासुदेवस्य श्रीभूमिनीला गोता पद्मावती नायिका समेत श्रीश्रीनिवासस्वामिसन्निधौ अस्याः देवदेव्याः भगवत्याः श्रीपद्मावतीनायक्याः प्रीत्यर्थम् राजराष्ट्राभिवृद्ध्यर्थम् लोकक्षेमाभिवृद्ध्यर्थम् कल्याणमहोत्सवकर्मणि अस्य यजमानस्य गोत्रोद्भवस्य ఉభయదారులు మీ యొక్క గోత్రం పేరు నక్షత్రం మరియు మీ కుటుంబ సభ్యుల యొక్క నక్షత్రము రాశి పేరును స్మరించుకోవలసిందిగా కోరుచున్నాం। సర్వేషాం భక్తానాం క్షేమస్థైర్య వీర్య విజయ ఆయుః ఆరోగ్య ఐశ్వర్యానాం అభివృద్ధ్యర్థం ధర్మార్థ కామ మోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం రాజద్వారే సర్వకార్యానుకూల సిద్ధ్యర్థం అరోగ దృఢగాత్ర వజ్ర శరీరతా సిద్ధ్యర్థం శ్రీ పద్మావతీ నాయికా సమేత శ్రీ శ్రీనివాస స్వామి పరిపూర్ణ కృపా కటాక్ష సిద్ధ్యర్థం సమస్త సన్మంగళావాప్త్యర్థం శ్రీపాంచరాత్ర భగవత్ శాస్త్రోక్త విధానేన కళ్యాణ మహోత్సవం ఆచార్య ముఖేన కరిష్యే శ్రీ పద్మావతీ ప్రియతాం प्रियतां भगवती पद्मावती सर्वारिष्ट शांतिरस्तु। मंगलवाद्यम
ಶೃಂಗೋಪಾಮಿಪದ್ಯಮಾನಂ ರೋಚದೆ ಸಹಾದಭಗ್ನಿತ್ರಪದಾಗಡಾಗಂ ದೇವೇನ ಪಿತ್ರಾ ಸಕುಂಭೋರ್ಜೇನ ರೋಚಿಷ್ಟ ಧರ್ತಾ ದೇವೋ ವಿಭಾ ಸಿರಜಸಃ ಪೃಥಿವ್ಯಾ ಧರ್ತಾ ವರೋ ರಂಧ್ರಕ್ಷಸ್ಥ ಧರ್ತಾ ಧರ್ತಾ ದೇವೋ ದೇವಾನಾಂ ಅಪಕ್ಷಸ್ಥ ಭೋಜಾಃ ಹೃದಯ ತ್ವಾಮನದೇತ್ವಾ ದಿವೇತ್ವಾ ಸೂರ್ಯಾಯತ್ವಾ ಊರ್ಧ್ವಮಿಮಮಧರಂ ಕೃಧಿ ದಿವಿ ದೇವೇ ಜಹೋತ್ರಾ ಯಚ್ಛಾ ವಿಷ್ಣೋಹಾಂ ಭವಾಂ ಪದೇ ವಿಶ್ವಸ್ಯ ಭವನತ್ಪದೇ ವಿಶ್ವಸ್ಯ ಮನಸತ್ಪದೇ ವಿಶ್ವಸ್ಯ ವಚತತ್ಪದೇ ವಿಶ್ವಸ್ಯ ರಪತತ್ಪದೇ ವಿಶ್ವಸ್ಯ ಬ್ರಹ್ಮಣತ್ಪದೇ ದೇವಸ್ಲೋ ದೇವಕರ್ಮ ದೇವಾನ್ ಪಾಹೀರ ಭೋಜಾಂ ವಾಚವಕ್ತೇನ ಯಚ್ಛರೇ ಭಾಜವಂ ಗರ್ಭೋ ದೇವಾನಾಂ ಪಿತಾಮದೀನಾಂ ಮತಿ ಪ್ರಜಾನಾಂ ಮತಿ ಕವೀನಾಂ ಸಿಂಧೇವೋ ದೇವೇನ ಪವಿತ್ರಾಯ ನಿಷ್ಠಾತಂ ಭೂರ್ಜೇಣಾನುಕ್ತ ಆಯುರ್ಧಾತ್ಮವತ್ಮಭ್ಯಂ ಧರ್ಮವಚ್ಚೌದಾಸಿ ಪಿತಾನೋ ದಿವಿತಾನೋ ಬೋಧಾ ಆಯುರ್ಧಾತ್ಮನೋಧಾ ಪಯೋಧಾಃ ವಚ್ಚೌಡಾ ತ್ರಿವಣೋದಾ ವಚ್ಚೌಡಾ ಪರಿಬೋಧಾ ತ್ರಿವಣೋರಾಃ ಅಂತರಿಕ್ಷ ಪ್ರೌರೋರ್ಬಲೀಯಾನ್ ಅಂತರಿಕ್ಷಪ್ರೌರೋರ್ವರೀಜಾನ್ ಅಶೀಭಿ ಕಾಮಾಗುಂಸೀ ತ್ವಮಗ್ನೇ ಗೃಹಪತರ ವಿಷಾಮಸಿ ವಿತ್ವಾಸಾಂ ಮಾನುಷೀಣಾಂ ಕರಂ ಭೂತ್ಭರಜ ವಿಷ್ಠಭಾಷ್ಯಂಹುತಃ ಸ್ನೇಧಾರಕಂ ಶತಕುಂಹಿಮಾನಃ ರಂಧ್ರಾವಿಡಕುಂ ಹಾರ್ತಿರಾನಂ ಯಹೈವರಾತಜಸ್ಮಿನ್ ರೋದೋಚ್ಚೈ ನದೀದೇಶ ಪೇಜಾ ತುರೇತಾರೇ ತೋತಧಾನಾ ವೀರಂ ವಿದೇ ಯದವ ಸಂದೃಶಿ ಮಹಾಕುಂ ರಾಜತ್ಕೋಶೇ ನವಿಜೋಹಂ ರೋಚದೇ ಸೂರ್ಜಾಯತ್ವ ದೇವಸ್ಥಿತ್ವಾದಿವರುಪ್ರದವೇ ಬಾಹುಭ್ಯಾಂ ಊಷ್ಣೋತ್ತಾಭ್ಯಾಮಾದದೆ ಹರಿತ್ಯೈರಾಸ್ಮಾಸಿ ಇಡಜೇಹಿ ಅಜಿತಜೇಹಿ ಸರಸ್ವತ್ಯೇಹಿ ಅಸಾವೇಹಿ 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 ಅರಿತ್ಯಾ ಉಷ್ಣಿಜಮಿ ವಾಜುರಶ್ಚೈಡ ಪೂಷಾ ಕೋಪಾಪಸರ್ಜತು ಅಶ್ವಿಭ್ಯಾಂ ಹೃದಯ ಪಜ ನಸ್ತೆ ತನಶ್ರಜೋಜೋ ಮಜೋ ಭೋ ಜೇನ ವಿಶ್ವಾ ಪಶ್ಯತಿ ಭಾರ್ಯಾಣಿ ಯೋರತ್ನಧಾವಸುವಿದ್ಯಸ್ಸುರತ್ರ ಸರಸ್ವತೀತಾಮಿಹ ಧಾತವೇಕ ಉಸ್ರಘರ್ಮಗುಂಶಿಕುಂಶ ಉಸ್ರಘರ್ಮಂ ಪಾಹಿ ಘರ್ಮಾಯಿಷಿಕುಂಶಾ ಬೃಹಸ್ಪತಿ ಸ್ವೋಪಸೀದತೋ ದಾನವಸ್ಥಭೇರವಃ ವಿಶ್ವಕ್ವರತೋ ಲೋಹಿತೇನ ಅಶ್ವಿಭ್ಯಾಂ ಪಿನ್ವಸ್ವ ಸರಸ್ವತ್ಯೇ ಪಿನ್ವಸ್ವ ಊಷ್ಮೇ ಪಿನ್ವಸ್ವ ಬೃಹಸ್ಪತಿಜೇ ಪಿನ್ವಸ್ವ ಇಂದ್ರಾಜ ಪಿನ್ವಸ್ವ ಇಂದ್ರಾಜ ಪಿನ್ವಸ್ವ ಗಾಯತ್ರೋಸಿ ತ್ರೈಷ್ಟು ಭೂಸಿ ಜಾಗತಮಸಿ ಸಹೋರ್ಜೋ ಭಾಗೇನೋಪಮೀಹಿ ಇಂದ್ರಾತ್ಮನಾಮಧನಸ್ವಾರಘತ್ಯ ಧರ್ಮಂ ಪಾದಮದವೋಚಿತಾವಟೋತ್ಸಾಹಾತ್ವಾಸೂರ್ಯಸ್ಯ ರಶ್ಮಿಯೇ ವೃಷ್ಟಿವನಜೇ ಭೂಮಿ ಮುಧೋ ಅವಿರಸಿ ಸೂರ್ಯಸ್ಯ ರವಸ್ತವ ಜಾವಾಭ್ಯಭೀಭ್ಯಾಂ ವಾಪರಿಗೃಹಾಮಿ ಸುಂದರಕ್ಷೇಣ ಕೋಪಯಚ್ಛಾಮಿ ದೇವಾನಾಂ ದೇವಾನಾಂ ಪಾಪದೃಣಾಮನು ಮದೋ ಭಕ್ತಪುಂಸಕೇಜಂ ತೇಜೋಸಿ ತೇಜೋನುಪ್ರೇಹಿ ದಿವಿಸ್ಪೃಣ್ಣಾಮಾಹಿಗುಂಸೀ ಅಂತರಿಕ್ಷಸ್ಪೃಣ್ಣಾಮಾಹಿಗುಂಸೀ ಪೃಥಿವಿಸ್ಪೃಣ್ಣಾಮಾಹಿಗುಂಸೀ ಸುಭರತ ಸುವರ್ಣೀಯಚ್ಛ ದಿವೈಯಚ್ಛ ದೇವೋಮಾ ಪಾಹಿ ದೇಹಿ ಪಾಹಿ ಮನ್ವಜ ಸಮುದ್ರಾಯ ತ್ವಾಪಾದಾಯ ಸ್ವಾಹ ಸಲಿಲಾಯ ತ್ವಾಪಾದಾಯ ಸ್ವಾಹ ಅನಾದೃಷ್ಟ್ಯಾಯ ತ್ವಾಪಾದಾಯ ಸ್ವಾಹ ಪ್ರತಿಧೃಷ್ಟ್ಯಾಯ ತ್ವಾಪಾದಾಯ ಸ್ವಃ ಅವಸ್ಯವೇ ತ್ವಾಪಾದಾಯ ಸ್ವಃ ದುವಸ್ವದೆ ತ್ವಾಪಾದಾಯ ಸ್ವಃ ಶಿಮಿತ್ವದೆ ತ್ವಾಪಾದಾಯ ಸ್ವಃ ಕಗ್ಗಜೇ ತ್ವಾವಸುಮದೆ ಸ್ವಃ ಸೋಮಾಯ ತ್ವಾ ರುದ್ರವದೆ ಸ್ವಃ ವರುಣಾಯ ತ್ವಾ ರಿತ್ಯವದೆ ಸ್ವಃ ಬೃಹಸ್ಪರಜೇ ತ್ವಾ ವಿಶ್ವದೇ ವ್ಯಾವದೆ ಸ್ವಃ ಸವಿತ್ರೇ ತ್ವಾ ಭೂಮದೆ ವಿಭೂಮದೆ ಪ್ರಭುಮದೆ ವಾಜಪತೆ ಸ್ವಃ ಜಮಾಹಿತ್ವಾಂಗದಸ್ವದೇವದುಮದೆ ಸ್ವಃ ವಿಶ್ವಾಶಾಲಕ್ಷಣವದು ವಿಶ್ವಾನ್ ದೇವಾನಜಾಡಿಹ ಸ್ವಃ ಕೃತಸ್ಯ ಘನ್ಮಿತ್ಯ ಮಧೋ ಪ್ರವರಮಶ್ವಿನಾ ವಹಾಗ್ನೇಯ ಜಗ್ನಿಜಾಜ ಸೈನ್ಯಚರ್ಭಿ ಅಶ್ವಿನಾ ಧರ್ಮಂ ಪಾದಗುಂಹಾತ್ಯಮಾನಂ ಮಹತ್ಯವಾಭಿರೋಚುಭಿಃ ಅನುವಾಂಜಾವಾ ಪೃಥಿವೀಮಪುಂಸಾತಾಂ ಸ್ವಾಹೇಂದ್ರಾಜ ಸ್ವಾಹೇಂದ್ರಾವಟ್ ಘನ್ಮಮಪಾದಪಶ್ವಿನಾಹಾತ್ಯಮಾನಂ ಮಹತ್ಯವಾಭಿರೋಚುಭಿಃ ಮನುಭಾಂಜವಾ ಪೃಥಿವೀ ಅಮಪುಂಸಾಧಾಂ ತಂ ಪ್ರಾವ್ನಿ ಧಾವಡೋ ನಮೋ ದಿವೇ ನಮ ಪೃಥಿವ್ಯೈ ದ್ವಿಧಾ ಇಮಂ ಯಜ್ಞಂ ಯಜ್ಞಮಿಮಂ ದ್ವಿಧಾಃ ದಿವಂ ಗಚ್ಛ ಅಂತರಿಕ್ಷಂ ಗಚ್ಛ ಪೃಥಿವೀಂ ಗಚ್ಛ ಪುಂಜ ಪ್ರದಶೋ ಗಚ್ಛ ದೇವಾನ್ ಘನ್ಮಪಾನ್ ಗಚ್ಛ ರೂಂ ಘನ್ಮಪಾನ್ ಗಚ್ಛ ವಿಷೇ ಪೀಪಿಹಿ ಊರ್ಜೆ ಪೀಪಿಹಿ ಬ್ರಹ್ಮಣೇ ಪೀಪಿಹಿ
क्षत्राय वैपिः अभ्यप्रीभिः ओजधीभ्यप्रीभिः वनस्पतिभ्यप्रीभिः जापापृथिवीभ्याम् पीभिः भूताय पीभिः ब्रह्मवर्चसाय पीभिः यजमानाय पीभिः महिञ्ज्येष्ठ्याय पीभिः पुष्टीत्वा निम्नायत्वा इन्द्रजायत्वा भोज्यैत्वा धर्मा विधर्मामेन्यस्मि ब्रह्माणधारज चक्राणधारज विधुन्धारज अमीर्भावारसन्दज मनुष्यत्वा प्राणेशारजामि अमुना गहनिरर्थं गच्छायोत्मां वेत्सि इञ्च वयं विष्णुः पौष्णीशरसे स्वाहा ग्रावभ्य स्वाहा प्रतरेभ्य स्वाहा जावाभ्यमीभ्या उत्वाहा पितृभ्यो कर्मभ्यः स्वाहा रुद्राय रुद्रहोत्रे स्वाहा अर्जुर्केतनाधृषदां ज्योतिर्ज्योतिर्जागृतः रात्रिर्ज्योतिर्केतनाधृषदां ज्योतिर्ज्योतिर्जागृतः अपि परोमां होरात्रयीमा पाहि एषा देग्निधविदोतजातनिध्यत्वा राजुर्मेधाः वर्चसामाञ्जीः अपि परोमा रात्रजाह्नोमा पाहि एषा तेऽग्निधविदोतजातमिध्यत्वा आजुर्मेधाः वर्चसामाञ्जीः अग्निर्ज्योतिर्ज्योतिरग्निस्वाहा दूर्ज्योर्ज्योतिर्ज्योतिस्सूर्यस्वाहा भूस्वाहा आहुतगुं हविः मधुहविः इन्द्रदवेग्नो पितानो समामा यगुंसीः अश्यामते देव घर्म मधुमतो वादवतः पुतुमतः अङ्गिरस्वतस्वधाविनः असीमहित्वा मामा यगुंसीः वाहा त्वा सूर्यस्य रश्मिभ्यः वाहा त्वा नक्षत्रेभ्यः धर्मजाते दिविशको जागायत्रे छिन्दुसि या ब्राह्मणे विद्धानी तान्तजेतेन वेदे स्मः ब्रह्मजातेन्दृक्षेषु को यात्रैश्चुभे छिन्दुसि या राजन्ये जाग्नीध्रे तान्तजेतेन वेदे स्वः कर्मजाते पृथिव्याकुंसुकुम् या जागते छिन्दुसि या वैश्वे जागरुधि तान्तजेतेन वेदे स्वः अनुनोद्यानुमतिः अन्विदनुमते त्वम् दिवस्त्वा परत्वाजाः अन्तरिक्षस्तनुभवाहि पृथिव्यास्मा धर्मणा वजमनुप्रामनुपविता युज्यते ब्रह्मणस्वापरत्वाजाः क्षत्रस्तनुभवाहि विजत्वा धर्मणा वजमनुप्रामनुपविता युज्यते प्राणस्यत्वापरस्वायी चक्रुरस्तनुभवाहि श्रोत्रस्यत्वा धर्मणा वजमनुप्रामनुपविता युज्यते वल्गुरसि संयुधाजाः शिशुर्जनधाजाः सञ्चवक्षिपदचवक्षी चुरस्रुत्यश्रमसप्रधाः अभद्वेषो अभक्वरः अन्यद्व्रतस्य षष्ठीम घर्मीदत्वेन्नमेतत्पुरेशम् तेन वर्धस्वचा चप्याजस्व वर्धशीमहि च वयम् आचप्यासि शीमहीरन्तर्नामादुर्वियोगन्धर्वः रन्तर्नामादुर्वियोगन्धर्वः रस्मिरे वद्वद्धविध्यानम् अग्निरध्यक्षाः रुद्रोधिपतिः महामाजुषा सम्प्राणेन संवत्यसा संवयसा सङ्गोपत्येनातगुं राजस्मोषेण व्यसौ योत्मान् वेत्ति इन्द्रवयं विष्णुः अचिक्रदद्वृषा हरिः महान् मित्रो नदर्शरः अतगुं दूर्येण रोचते चरससमुद्रजोरिः इन्द्रदक्षः श्रीनर्दावा हिरण्यपक्षश्युपनोभरण्युः महान् सधस्थे ध्रुवानिषद्धः नमस्ते स्वमामायगुंसीः विश्वावसुगुंसो मगन्धर्वम् आपो ददृशुषीः तदृतेनाव्याजन् तदन्ववैत इन्द्रोदारहाणासाम्बरसूर्यस्य परधीगोरपश्यत् विश्वावसुरभितन्नो गृणादुर्वियोगन्धर्वो रुचतो विमानः यत्वाघा सत्यमुदजन्म विद्म धियो हिन्मानो धियन्नो व्यातसस्मिन्विन्दच्चरणे नदीनाम् पावृणोत्तरोऽस्मिन् प्रजानां प्राधान्यन्धर्वो मृतानुपोचरु इन्द्रो दक्षिणम् बलजानाधीनम् नैरत्वम् देवधर्मदेवो रूपानुपागाः इदमहं मनुष्यो मनुष्यानो गोमपीथानुमैः सह प्रजया सह रायत्पोषेण सुमित्रा न आपोदधे सिन्धो दुर्मित्रा त्वत्मी भूजातुः योऽस्मान् वेत्ति इन्द्रवैन्द्रिष्णः उद्धयन्द्रमसत्परे उदत्यञ्जित्रम् इममूषुत्यमस्मभ्यगुंसनिं गायत्रन्नबीजागुंसम् अग्निदेवेषु प्रवोचः याग्नीध्रेतान्तेन वैजे स्मः धर्मणा संयुधाजाप्यासशीमहि कोशेण निषत्तो विघ्नसन्वष्टौ च धीनां विजोषभीतं देवत्रा ज्योतिर्पादवनस्पतीनामोदधीनागोणसः वाजिनं त्वा वाजिनो मनजामः ऊर्ध्वं मनःस्वर्गम् अस्काञ्जो पृथिवीं स्कान्तभोर्भागाः
स्कन्नेमा विश्वा भवना स्कन्नो यज्ञ प्रजनयतु अस्कानजनिं प्राजनी आस्कन्नात् जायते वृषा आस्कन्नात् प्रजनशीमिः या पुरस्ताद् विद्युदापदौ धान्तजेतेन वैदे स्माहाजारक्षिणतः या पश्चादुजोत्तरतः जोपरिष्टात् विद्युदापदौ धान्तजेतेन वैदे स्वाहा प्राणाय स्वाहा व्यानाय स्वाहा पानाय स्वाहा चक्षुषे स्वाहा श्रोत्राय स्वाहा मनवे स्वाहा वाचेदरत्वच्चै स्वाहा पूष्णे स्वाहा पूष्णे श्रुते स्वाहा पूष्णे प्रबच्छाय स्वाहा पूष्णे नरंधिजाय स्वाहा पूष्णे घणजे स्वाहा पूष्णे नरुणाय स्वाहा पूष्णे साकेताय स्वाहा पुरस्षुष्मात्भाणन्नार्तबिभत्ति भारं पृथिवीन भूमा प्रशुक्रैतु देवी मनीषा अस्मत्सुतुष्टोर्धोनभाजी अर्चन्दजे के महिषामन्वत तेन सूर्यमधारजन्न तेन सूर्यपरोचजन्न घर्मशिरस्तदजमग्निः पुरीशमसि सम्प्रजम् प्रजजा पशुभिर्भवत् प्रजापरिस्नाधारयितु तजारे वरजाङ्गरस्वध्वभासीद यास्तेऽग्न आर्द्राजोऽनुजोजाः कुलाजिनीः एतेऽग्न इन्दवोजा उनाभजः यास्तेऽग्ने द्रव ऊर्जो नामाताभिस्त्वमुभजीभिः संविधानः प्रजाभिरग्ने त्रिमणिः सीदा प्रजापरिस्त्वाधारयितु तजारे वरजाङ्गरस्वध्वभासीद अग्निरसि वैश्वानरोऽसि संवत्सरोऽसि वरवत्सरोऽसि इदावत्सरोऽसि इदवत्सरोऽसि यद्वत्सरोऽसि वत्सरोऽसि तस्यैव सन्तशिरः ग्रीष्मो रक्षिणः पक्षः वर्षाः पुच्छम् शरदुत्तरः पक्षः हेमन्तो मध्यम् पूर्वपक्षाश्चरजः अपरपक्षाः प्रीषम् अहोरात्राणीष्टकाः तस्य ते मासाश्चार्धमासाश्च कल्पन्ताम् अर्थवस्ते कल्पन्ताम् संवत्सरस्ते कल्पताम् अहोरात्राणि ते कल्पन्ताम् एति प्रेतिवीति समित्युदिति प्रजापतिस्त्वासादयतु तजारे वदजाङ्गरस्वध्रुवः सीद भूर्भुवः सुवः ऊर्ध्व ऊष्ण ऊतरे ऊर्ध्वो नः पाह्यगुंहसः विधुन्दद्राणगुं समने बहूनाम् युवानगुं सन्तम् परितो जगार देवस्य पश्य काव्यम् महित्वा ज्याममार स ह्यस्तमार यदृते ह्यस्तमान यदृते चिदभिश्रिषः पुरा धर्तृभ्यः द्रुतः सन्धारा सन्धिम् मघवा पुरो वसुः निष्कर्ता विहृतम् पुनः निष्कर्ता विहृतम् पुनः पुनरूर्जाधारय्य मानो घर्मव्यथितो विव्यथो नः मानः परमधरम् मारजो नैः मोऽश्वस्मागुस्नमस्यन्तराधाः मार्द्रिजासो अभिगुरुवृधानः मानः क्रतुभिर्हीडितेभिरस्मान् विशासुनीते मापराधाः मानो रुद्रो निरृतिर्मानो अस्ता मा द्यावा पृथिवी हीडिशाताम् वनो मित्रावरुणाभ्यापदम् गन्वादीध्याथामिहनः सखाजा आर्त्यानाम् प्रसिदुर्हेतिः उग्राशरापाष्ठा घविषा परिणो वृणक्तु इमम् मे वरुणतत्त्वाजामि त्वन्नोऽग्ने त्वमग्ने यजासी उद्वजन्तमसस्परी उदुत्यम् क्षेत्रम् वयः सुपन्नाः भूर्भुवः सुवः मयित्यदिन्द्रियम् महत् मयिरक्षो मयि क्रतुः मयि धायि सुवीर्यम् दुषुर्घन्मो विभातु मे आकूत्या मनसा सह विराजा ज्योतिषा सह यज्ञेन पयसा सह ब्रह्मणा तेजसा सह सत्येन यशसा ब्रह्मणा तेजसा सह क्षत्रेण यशसा सह सत्येन तपसा सह तस्य दोहमशीमहि तस्य सुम्नमशीमहि तस्य भक्षमशीमहि तस्य रजिन्द्रेण पीतस्य मधुमतः उपहूतस्योपहूतो भक्षयामि यास्तेऽग्ने घोरास्तनुवः क्षुच्चतृष्णा च अस्नुक्चानाहुतिश्च अशनया च पिपासा च सेदिश्चामरिश्च एतास्तेऽग्ने घोरास्तनुवः ताभिर्मङ्गच्छा योऽस्मान्वेष्टी इञ्जभयन् विष्मः स्निग्च स्निहितिश्च स्निहितिश्च उष्णा च शीता च उग्रा च भीमा च सदाम्नी सेदिरनिरा एतास्तेऽग्ने घोरास्तनुवः ताभिर्मङ्गच्छ योऽस्मान्वेष्टी इञ्च भयन् विष्मः धनिश्चध्वान्तश्च ध्वनश्च ध्वनयज्ञश्च निलिम्बश्च विलिम्बश्च विक्षिपः उग्रश्च धनुश्च ध्वान्तश्च ध्वनश्च ध्वनयज्ञश्च सहसह्वागुश्च सहसह्वागुश्च सहमानश्च सहस्वागुश्च सहीयागुश्च सहसह्वागुश्च सहमानश्च सहस्वागुश्च सहीयागुश्च एत्यप्रेत्य विक्षिपः अहोरात्रे त्वोदीरजताम् अर्धमासास्त्वोदीञ्जयन्तु मासास्त्वाश्रपजन्तु
ऋतवस्त्वा पचन्तु संवत्सरस्त्वा हन्त्वसौ खट् फट् इहि छिन्धी भिन्धी हन्धी गट् इति वाचः क्रूराणि विगाजिन्द्रविचरन्त्पाशयस्व स्वपन्दमिन्द्रपशुमन्दमिच्छ वज्रेणामम्बोधय दुर्विदत्रम् स्वपतोऽस्य प्रहरभोजनेभ्यः अग्ने अग्निना संवदस्व मृत्यो मृत्युना संवदस्व नमस्तेऽस्तु भगवः सकृते अग्ने नमः द्विस्ते नमः त्रिस्ते नमः चतुस्ते नमः पञ्चकृत्वस्ते नमः दशकृत्वस्ते नमः शतकृत्वस्ते नमः आसहस्रकृत्वस्ते नमः अपरिमितकृत्वस्ते नमः नमस्तेऽस्तु मामाहिगुंसीः असृङ्मुखोरुधिरेणाव्यक्तः यमस्य दूतश्वपाद्विधावसि रुद्रस्वपन्नः कुणपन्निषेवसे यमस्य दूतः प्रहितो भवस्य चोभयोः यदेतद्वृकसो भूत्वा वाग्देव्यभिराजसि द्विषन्तम् मेभिराज तम् मृत्यो मृत्यवेन च स आर्त्यार्तिमाच्छतु यदीशितो यदि वा स्वकामी भयेण कोपति वाचमेताम् तामिन्द्राग्नि ब्रह्मणादम् विधानौ शिवामस्मभ्यम् कृणुतम् गृहेषु दीर्घम् दीर्घमुखि दुर्हणु मा स्म रक्षिणतो वदः यदि रक्षिणतो वदाद्विषन्तमेव बाधासै इत्थादुलोक आपुप्तत् हिरण्याक्षोजो मुखः रक्षसान्दूत आगतः तमितो नाशजाग्ने रेतद्भूतान्यन्वाविश्य दैवीम् वाचम् वदसि विशतो नः परावद तान्मृत्यो मृत्यवेन च तार्त्यार्तिमाच्छन्तु अग्निनाग्निः संवदताम् प्रसार्य सख्यौ पतसि सव्यमक्षिनिपेऽपि च मेहकस्य च नाम मत् पत्रिणा त्वाक्रमेऽहम्मि कण्वेन जमरग्निना विश्वावसोत्ब्रह्मणा हतः क्रमीणागुराजा अप्येजागुत्थपतिर्हतः अथो माताथो पिता अथोस्थूराधो क्षुद्राः अथो कृष्णाथो श्वेताः अथो आशातिका हताः श्वेताभिः सह सर्वे हताः आहरावद्य श्रुतस्य हविषो यथा तत्सत्यम् यदमुयमस्य जम्भयोः आदधामि तथा हि तत् खन् फन्मृसि ब्रह्मणा त्वा जपामि ब्रह्मणस्त्वा जपथेन जपामि घोरेण त्वा भृगूणाम् चक्षुषा प्रेक्षे रौद्रेण त्वाङ्गिरथाम् मनसाध्यायामि अघस्य त्वाधारजा विध्यामि अधरो मत्पद्यस्वासौ उत्तुदशिमिजावरि तल्पे जेतल्प उत्तुद गिरीगूरनुप्रवेशज मरीचीरुपसन्नुद यावदितः पुरस्नादुदजाति सूर्यः तावदितो मुन्नाशज योऽस्मान् वेष्टि किञ्च वजन् विष्मः भूर्भुवस्सुवो भूर्भुवस्सुवो भूर्भुवस्सुवः भुवोद्धाजिभुवोद्धाजिभुवोद्धाजि नृम्नायि नृम्नन् नृम्नायि नृम्नन् नृम्नायि नृम्नम् निधायो वाजि निधायो वाजि निधायो वाजि ये अस्मे अस्मे सुवर्णज्योतिः पृथिवी समित् तामग्निः समिन्धे आग्निगोतमिन्धे तामहगोतमिन्धे सामातमिद्धा आयुषा तेजसा वर्चसा श्रजा यशसा ब्रह्मवर्चसेन अन्नाद्येन तमिन्दाकु स्वाहा अन्तरिक्षगोतमिद् ताम् वायुः समिन्धे सा वायुगोतमिन्धे तामहगोतमिन्धे सा मातमिद्धा आयुषा तेरथा वर्चसा श्रजा यशसा ब्रह्मवर्चसेन अन्नाद्येन तमिन्दाकु स्वाहा द्यौः समित् तामारित्यः समिन्धे सारित्यगोतमिन्धे तामहगोतमिन्धे सा मातमिद्धा आयुषा तेरथा वर्चसा श्रजा यशसा ब्रह्मवत्यसेन अन्नाद्येन सबिन्दाकु स्वाहा प्राजापत्यामि समिरसिपत्यक्षजिनी भ्रातृविजहामि स्वाहा अग्ने व्रतपदे व्रतञ्जलिष्यामि रक्षके चिन्तन्मीराध्यताम् वायोव्रतपद आदित्यव्रतपदे व्रतानाम् व्रतपदे व्रतञ्जलिष्यामि रक्षके चिन्तन्मीराध्यताम् यौः समित् मामादित्यः समिन्धे सादित्यगोतमिन्धे तामहगोतमिन्धे सा मातमिद्धा आयुषा तेजसा
वच्चसाश्रयशसा ब्रह्मवच्चसेन अम्नाद्येन सबिन्दागुस्वाहा अन्तरिक्षकोसमिदो तां वायुस्समिन्धे सा वायुकोसमिन्धे सा महाकोसमिन्धे सा महातमिद्धा आयुषा तेजसा वच्चसाश्रयशसा ब्रह्मवच्चसेन अम्नाद्येन सबिन्दागुस्वाहा पृथिवी समिदो तामग्निस्समिन्धे साग्निकोसमिन्धे महाकोसमिन्धे सा महातमिद्धा आयुषा तेजसा वच्चसाश्रयशसा ब्रह्मवच्चसेन अम्नाद्येन सबिन्दागुस्वाहा प्राजापत्यामि समिदसितपत्रक्षयणि भ्रातृजहामि स्वाहा आदित्यव्रतपरे व्रतमदारशम् व्रतगन्तं मे राधि वायोव्रतपतेऽग्नि व्रतपदे व्रतानां व्रतपदे व्रतमदारशम् तरशगन्तं मे राधि शृण्वादप्पवदां माधरिश्वाजन्नस्तपद सूर्यः महानशम्भवन्तनुच्चगोरात्रिप्रदधीयताम् పిలువగాను పొద్దుగడ పుదురా కొత్త
ಮುದ್ದ ಪೆಂಡ್ಲಿ ಕೂತುರುವ ಕೋಮಲಿ ನೀವು. చిత్తములో పలి మాట సిగ్గులు వడక పతికి ఒత్తి విన్న వింతగదే ఉవిద నీవు. చిత్తములో పలి మాట సిగ్గులు వడక పతికి ఒత్తి విన్న వింతగదే ఉవిద నీవు. అత్తి చేయి వట్టుకొని అతడు పెనగగాను, అత్తి చేయి వట్టుకొని అతడు పెనగగాను, ఇత్తల నీవెంతకెంత గుట్టు చేసేవే, ఇత్తల నీవెంతకెంత గుట్టు చేసేవే. కొత్త పెండ్లి కూతురువ కోమలి నీవు, పొత్తుకు పిలువగాను పొద్దుగడ పుదురా. కొత్త పెండ్లి కూతురువ కోమలి నీవు. సేతలకెల్లా చేరి మొగ మూడితేను, వ్రాసి చూపగదవే వనిత నీవు. చేసిన సేతలకెల్లా చేరి మొగ మూడితేను, వ్రాసి చూపగదవే వనిత నీవు. శేషవెట్టి నీ మగడు చింది తప్పక చూడగా, శేషవెట్టి నీ మగడు చింది తప్పక చూడగా, రాశికెక్కే ఇంకాను శిరసు వంతురటవే, రాశికెక్కే ఇంకాను శిరసు వంతురటవే. ప్రాచీమను ప్రతిశుంభ్రే విద్వానగ్నేరగ్నే పరో అగ్నిర్భవే విశ్వ ఆశాదీత్యానో విభాష్యూర్జన్నోధే ద్విపదే చతుష్పదే క్రమధ్వమగ్ని నానాకముక్షగంహస్తేషు బిభ్రదః దివపృక్షగంగవర్గద్వాదేవేభిరాధ్వం పృథివ్యా అహముడంతరిక్షమారోహమంతరిక్షాద్యవమారోహం దివో నాగస్య పృష్టాత్ సువర్జ్యోతిరగామహం సుపర్యంతో నాపేక్షుందాద్యానూరోహం తిరోదసీ యజ్ఞే విత్వదోధారగూ సు విద్వాగూతో వితేనిరే అగ్నే ప్రేహ ప్రథమో దేవజదాంజుదేవానామతమత్యానాం ఇయక్షమాణా భృగుభిః సజోషా సువర్యంతో యజమానా స్వస్తి నక్తోషా సాదమనసా విరూపే ధాపజే దేశ శుభేకగూ సమీతి ద్యాభాక్షామారుక్మోంతర్విభాదేవాగ్నిం ధారయంద్ర వినోదాః అగ్నే సహస్రాక్షశతమూర్ధం ఛదంతే ప్రాణా సహస్రముపానాః
सहस्रस्य राजेशे रुक्मी देविधेमवादाय स्वाहा सुपर्णोऽसि गरुत्मान् पृथिव्यागुंसीद पृष्ठे पृथिव्यासीद भासान्तरिक्षमा प्रणज्योतिषा दिवमुत्तभान तेजसा दशबुद्रगुम्हा आजुह्वानः सुप्रदीकः पुरस्तादग्ने स्वायोनिमासीदसाध्या तस्मिन् सदध्येऽध्युत्तरस्मिन्नजमानश्च सीदत प्रेद्धोऽग्नेदीरिः पुरोणोजस्रजा सूम्याजविष्ठा पागुंशश्वन्त उपजन्ति वादाः विधेमदे परवे जन्मन्नग्ने विधेमस्तो मैरवरे सतथे यस्माद्योनिर्दार्धाजतेदम् मृत्वे हवीगुंसुजुहरे समिद्धे तागुंसमितर्वरेण्यश्च चित्रामाहम् वृणे सपतिम् विश्वजन्याम् यामश्च कण्वो दुहत्प्रवीणागुंसहत्रधारा ओम् इरम् विष्णुर्विचक्रमे त्रयधान दधे पदम् समूढमस्य भागं सुरे पूर्णाहुति मुत्तपाञ्जहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अधोऽयं वै पूर्णाहुतिः अस्यामेव प्रतिरिद्धति ओम् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुभक्त्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् సెట్లున్నది
గాటపుతన విద్యలు కందము నీడు చీటక పూచమట చిట్లు గందాలట మేటి దొర పిలువరే మెరసీనట చీటక పూచమట చిట్లు గందాలట మేటి దొర పిలువరే మెరసీనట సిగ్గరి పెండ్లి కొడుకు చేరి చూదము చేరి చూదము Thank you.
Oh.